शान्तिः। श्रीमहागणाधिपतये नमः। यथाशक्तिः नारिकेलमृतनैवेद्यं समर्पयामि। ॐ प्राणाय स्वाहा, पानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये पानयं समर्पयामि। हस्तो प्रक्षालयामि, पादौ प्रक्षालयामि, शुद्ध आचमनीयं समर्पयामि। ताम्बूलार्धक्षतां समर्पयामि। भोगे परे च कर्पूरे नागमल्लीधरेरुतं मुक्ताचोलसमायुक्तं ताम्बूलं प्रदर्ह्यताम्। तुण्डाय धीमहि तन्नो प्रचोदयात्। श्री महागणाधिपतये नमः। पादारब्धयोः वेदोक्त दिव्य सुवर्ण मन्त्रपुष्पं समर्पयामि। आत्मपदसमर्पमपराधपूर्वक नमस्कारां समर्पयामि। नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः। श्रीवेङ्कटेशो वासुदेव प्रद्युम्नामित विक्रमः सङ्कर्षणादृद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभ वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भोवन्तैकमोजगः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्दगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इति रङ्कीर्तितं यस्य विष्णोर्वदिदेचुतः। त्रिकाले पटे नित्यं पापं तस्य न विद्यते। राजद्वारे पटे अद्घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत्। रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्त संशयः। ऐश्वर्यं राजसनवानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदण्ड्रूणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करणीतीरे रमया सह मोदते। कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन। वेङ्कटेश वेङ्कटेश समो देवो न भूतो न भविष्यति। एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिमहात्म्ये श्रीलक्ष्मी वेङ्कटेशाय नमः। नानाविधपरिमळपत्रपुष्पाक्षतनामावलिपूजां समर्पयामि। हरिणीं सुवर्णरतदश्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदा ममावह आवह जातवेदा लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं संवरजानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमवह्वये श्रीर्मा देवी जुजदा तां सोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिह वक्वये श्रियं चन्द्रां प्रभासां यतता ज्वलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां तां वृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोद बिल्वः तस्य बलानि तपसानदन्तमायान्तरायाश्च बाह्या अलक्ष्मी उपहितमां देवतगः कीर्तिश्च मणिना सह।